गुरुभ्यो नमः। अथ श्रीस्तोत्रम्। पुष्कर उवाच। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजा जयार्थं स्तुतियाचरे। इन्द्र उवाच। नमस्ते सर्वलोकानां जननी अब्धिसम्भवां श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षः स्थलस्थितां त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्या रात्रिः प्रभाभूतिर्मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवी त्वं विमुक्ति फलदायिनी अन्वीक्षिकी त्रयीवार्ता दण्डनीति स्वमेव च सौम्या सौम्यं जगद्रूपं त्वय्येतद्देवि पूरितं का त्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगी चिन्त्य गदाभृतः त्वया देवी परित्यक्तं सफलं भुवनत्रयं विनष्टप्राय अभवत्व येदानीं समेधितं दारः पुत्रस्तथागारं सुयद्धान्यधनादिकं भवत्येतन्महाभागे नित्यत्वदीक्षणानृणाम् शरीर आरोग्य ऐश्वर्य अरिपक्षक्षयः सुखम् देवी त्वद्दृष्टिद्रष्टानां पुरुषाणां न दुर्लभम् त्वम् अम्बा सर्वभूतानां देवदेवो हरिः पिता त्वय्येत विष्णूनां चाम्ब जगद्व्याप्तं चराचरम् मानं कोशं तथा कोष्ठं मा गृहं मा परेक्षदं मा शरीरं कलत्रं च त्वयेथाः सर्वपावनी मा पुत्रान् मा सूयद्वर्गान् मा पशून् मा विभूषणम् त्वजेथा मम देवस्य विष्णुवक्षः स्थलालये सत्येन समशौचाभ्यां तथा शीलादिभिर्गुणैः त्वज्यन्ते नरः सद्यः सन्त्यक्ताः ये त्वयामले त्वयावलोकितः सद्यः शीलाधेरखिलैर्गुणैः कुलेश्वर्येश्च युज्यन्ते पुरुषा निर्गुणा अपि श्लशाद्यः स गुणीधन्यः स कुलीनः स बुद्धिमान् स शूरः स च विक्रान्तो यस्त्वया देवी वीक्षितः सद्यो वैगुण्य आयान्ति शीलाद्यः सकुलागुणाः पराङ्गमुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे न वर्णयितुं शुक्ता गुणजिव्यापि वेधसः प्रसीद देवी पद्माक्षी नास्मात्म्याक्षीः कदाचन। पुष्कर उवाच। एवं स्तुता ददो श्रीश्च वरमिन्द्राय चेप्सितं सुस्थिरत्वं च राजस्य संग्राम विजयादिकं स्वस्तोत्रपाठश्रवण कर्तॄणां भुक्तिमुक्तिदं श्रीस्तोत्रं सततं तस्मात् पठेच्च शृणुयान्नरः इति श्रीस्तोत्रकथनं सम्पूर्णम्।